संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठ में हमने संस्कृत संभाषण का खूब अभ्यास किया। संस्कृत में किस अवसर पर कैसे बोलना चाहिए यह भी जान लिया। इस पाठ में हम वाक्य रचना के बारे में थोड़ा जानकारी प्राप्त करेंगे। नमो नमः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां हार्दं स्वागतम्। वयं पूर्वतनेषु पाठेषु संभाषणस्य विषये बहून् अंशान् ज्ञातवन्तः। नित्यजीवने संस्कृतेन कथं संभाषणं करणीयम् इति विषये बहुविधान् अभ्यासान् कृतवन्तः। अस्मिन् पाठे विशेषतया वाक्यरचनां विषये अधिकं जानीमः। अहम् इदानीं 3 वाक्यानि लिखामि। पश्यन्तु। एतानि 3 वाक्यानि एकवारं पठन्तु। समीचीनम्। एतेषु सर्वेषु वाक्येषु बहूनि पदानि सन्ति। रामः राधा मित्रं पठति लिखति वदति। अत्र एतेषां पदानां एवं विभागः कर्तुं शक्यते। एते सर्वेपि पठति लिखति वदति, एते सर्वेपि तिङन्ताः। एते सर्वेपि तिङन्ताः। एते के तिङन्ताः। एवमेव रामः राधा मित्रम्, एते सर्वेपि सुबन्ताः। एकवारं वदन्तु। एते सर्वे सुबन्ताः। एते सर्वे तिङन्ताः। सुबन्ताः तिङन्ताः। अतः वाक्यं नाम किम् इत्युक्ते सुबन्तानां तिङन्तानां समूहः एव वाक्यम्। तन्नाम एकस्मिन् वाक्ये सुबन्तः अपि भवति तिङन्तः अपि भवति। सुबन्तानां तिङन्तानां समूहः एव वाक्यम्। ज्ञातं वा? अब आप जान गए होंगे कि सुबंत और तिङन्त रूपों से वाक्य बनता है। इनमें सुबंतों के बारे में अधिक जानकारी प्राप्त करेंगे। वयम् इदानीं सुबन्तानां विषये किञ्चित् अधिकं ज्ञानं प्राप्नुमः। रामः सीता पुष्पं लता ग्रन्थः हस्तः एषः इत्यादयः सर्वेपि सुबन्ताः। इदानीं भवन्तः अपि एकम् एकं सुबन्तं वदन्तु। आरम्भं करोतु। कृष्णः। कृष्णः। अहं कांश्चित् अत्र लिखामि। समीचीनम्, उत्तमं। कृष्णः। भवान् वदतु। शिवः। शिवः। उत्तमं। पुष्पं। पुष्पम्। उत्तमम्। अग्रे। गुरुः। गुरुः। गोविन्दः। गोविन्दः। नदी। नदी। उत्तमम्। हाँ, भवान् वदतु। वरुणः। वरुणः। रमा। रमा। मेखला। मेखला। लता। लता। सीता। सीता। वृक्षः। वृक्षः। ज्ञानम।
ज्ञानम, शिला, शिला, उत्तमम। पर्वतः, पर्वतः, पुस्तकं, पुस्तकम, हारः, हारः, उत्तमम्। एते सर्वेपि सुबन्ताः। एतेषु सुबन्तशब्देषु त्रिविधाः शब्दाः सन्ति। केचन पुल्लिङ्गाः शब्दाः, केचन स्त्रीलिङ्गाः शब्दाः, केचन नपुंसकलिङ्गाः शब्दाः। कृष्णः, वृक्षः, हारः, एते पुल्लिङ्गशब्दाः। एवमेव रमा, नदी, शिला, एते स्त्रीलिङ्गशब्दाः। पुष्पं, ज्ञानं, पुस्तकं, एते नपुंसकलिङ्गशब्दाः। एवं शब्दाः त्रिविधाः, पुल्लिङ्गशब्दाः, स्त्रीलिङ्गशब्दाः, नपुंसकलिङ्गशब्दाश्च इति। त्रिविधाः शब्दाः के वदन्तु? पुल्लिङ्गशब्दाः, स्त्रीलिङ्गशब्दाः, नपुंसकलिङ्गशब्दाः। बहु समीचीनम्। श्रीमन्, कः शब्दः किं लिङ्गः इति कथं ज्ञातव्यम्? उत्तमः प्रश्नः। एकां सामान्यव्यवस्थां बोधयामि। यथा कृष्णः, वृक्षः, हारः इत्यादयः शब्दाः, येषाम् अन्ते विसर्गः अस्ति, ते शब्दाः पुल्लिङ्गशब्दाः। एतस्य अपवादाः अपि सन्ति, किन्तु सामान्यतः एवं चिन्तयितुं शक्यते। एवमेव रमा, नदी, शिला इत्यादयः शब्दाः, येषाम् अन्ते आकारः अस्ति अथवा ईकारः अस्ति, ते शब्दाः स्त्रीलिङ्गशब्दाः। एवमेव पुष्पं, ज्ञानं, पुस्तकम् इत्यादयः शब्दाः, येषाम् अन्ते अम् इति अनुस्वारः श्रूयते, ते शब्दाः नपुंसकलिङ्गशब्दाः। एवं सामान्यतः चिन्तयितुं शक्यते, परन्तु एतस्य अपवादभूताः अन्येपि बहवः शब्दाः सन्ति, तथापि सामान्यतः एवं चिन्तयितुं शक्यते। एतद्विषये स्पष्टज्ञानं प्राप्तव्यं चेत् कोशतः एव प्राप्तव्यम्। अमरकोशः इत्यादयः कोशाः सन्ति, तेषां परिशीलनेन एव स्पष्टज्ञानं प्राप्तव्यम्। इदानीं वयं कांश्चित् पुल्लिङ्गशब्दान् स्मरामः। तदर्थं भवन्तः सर्वेपि एकम् एकं पुल्लिङ्गशब्दं वदन्तु, तस्य अन्ते विसर्गः भवेत्। वदन्ति वा? आरम्भं करोतु। कृषिकः, कृषिकः, विद्यालयः, उत्तमम्। वायुः, दीपः, किञ्चः, आपणः, चषकः, पुनः वदतु। चषकः, उत्तमम्। हस्तः, पुत्रः, पुत्रः, उच्चैः वदतु, धैर्येण। पुत्रः, उत्तमम्। केशः, नखः, चमसः, आसन्दः, कटः, ग्रन्थः, मार्गः। इदानीं सर्वे एकम् एकं नपुंसकलिङ्गशब्दं वदन्तु, अन्ते अम् इति भवेत्। आरम्भं करोतु। भवनम्, उत्तमं। पत्रं, नगरं, करपत्रं, पर्णं, सम्भाषणं, युतकं, कमलं, समीचीनं। स्थानं,
पुष्पं पुस्तकं नयनं वातायनं फलकं धान्यं मधुरं यजनम् इदानीं सर्वेपि एकम् एकं स्त्रीलिंग शब्दं वदन्तु। शब्दस्य अन्ते आ अथवा ई इति भवेत्। आरम्भं करोतु। भवती आरम्भं करोतु। नासिका लता विद्या मार्जनी घटी उत्पीठिका माला सती जिह्वा समीचीनं। भवान् वदतु। लेखनी स्थालिका जननी शाटिका भगवद्गीता वाटिका देवी वेदिका। शब्दानां लिङ्गव्यवस्थां भवन्तः इदानीं सम्यक् ज्ञातवन्तः। इदानीम् अन्यम् एकं विषयं वयं जानीमः। रामः, गजः, पाठः। रामः, गजः, पाठः, एते सर्वे शब्दाः पुल्लिङ्गशब्दाः। वयं तत् ज्ञातवन्तः। एते सर्वे शब्दाः अकारान्त पुल्लिंग शब्दाः। एते शब्दाः के? अकारान्त पुल्लिंग शब्दाः। कः अर्थः? एतेषां शब्दानाम् अन्ते अकारः अस्ति। राम, गज, पाठ इति एतेषां शब्दानाम् अन्ते अकारः अस्ति। येषां शब्दानाम् अन्ते अकारः अस्ति ते शब्दाः अकारान्ताः शब्दाः। ज्ञातम्? समीचीनं। रामः इति अकारान्तशब्दः, गजः अकारान्तशब्दः। तर्हि कः शब्दः किमन्तः इति कथं ज्ञातव्यम्? एतत् ज्ञातव्यं चेत् अस्माभिः वर्णानां विभागः ज्ञातव्यः। राम शब्दे केचन वर्णाः सन्ति, तेषां विभागः अस्माभिः ज्ञातव्यः। यथा राम शब्दे ऋ आ म आ राम। के वर्णाः सन्ति अत्र? एते वर्णाः सन्ति। अन्ते कः वर्णः अस्ति? अवर्णः अस्ति, अकारः अस्ति। अतः एषः शब्दः अकारान्तः शब्दः। अन्ते यः वर्णः अस्ति तदन्तः शब्दः भवति। तर्हि इदानीं वदन्तु, गजः इत्यत्र के वर्णाः सन्ति? सावधानेन। तर्हि गजशब्दः किमन्तः शब्दः? अकारान्तः शब्दः। पाठः इत्यस्य वर्णविभागं कुर्मः। प आ ठ आ। अन्ते कः वर्णः अस्ति? अकारः। अ अस्ति, अकारः अस्ति। अतः पाठशब्दः किमन्तः शब्दः? अकारान्तः शब्दः। अतः एव रामः, गजः, पाठः इत्यादयः अकारान्त पुल्लिंग शब्दाः इति वदामः। ज्ञातं वा? शब्द का मूल रूप प्रातिपदिक कहलाता है। प्रातिपदिक का अंतिम वर्ण
जो होता है उससे उन शब्दों का अंत निर्णय होता है, जैसे राम। इस प्रातिपदिक में अंतिम वर्ण अ है और इसीलिए ये अकारांत शब्द है। वर्ण विभागं भवन्तः ज्ञातवन्तः। इदानीं भवतां मध्ये केचन एकं शब्दं वदन्तु, वर्ण विभागं कुर्वन्तु। वदतु। शुक, श उ क आ शुकः अकारान्तः शब्दः। उत्तमम्। करः क अ र अ करः अकारान्तः शब्दः। अकारान्तः शब्दः। पुनः वदतु। अकारान्तः शब्दः। उत्तमम्। खग, ख अ ग अ खगः किमन्तः शब्दः? अकारान्तः शब्दः। उत्तमम्। पाद प आ द आ अकारान्तः शब्दः। उत्तमम्। देव द ए व आ देवः अकारान्तः शब्दः। उत्तमम्। दीपः द ई प आ अकारान्तः शब्दः। बहु समीचीनं। वर्णविभागं भवन्तः इदानीं सम्यक् ज्ञातवन्तः। रामः, गजः, पाठः इत्यादयः अकारान्तशब्दाः। एवमेव अन्येपि शब्दाः सन्ति, यथा कवि। एतस्य वर्णविभागं वदन्तु। कवि वदन्तु। व ई। एवमेव रवि। एतस्य वदन्तु। व ई। अन्यं शब्दं वदामि। कपि। एतस्य वर्णविभागं वदन्तु। प ई। कवि, रवि, कपि शब्दाः सन्ति। एतेषां शब्दानाम् अन्ते कः वर्णः अस्ति? इकारः अस्ति। अतः एते सर्वे इकारान्ताः शब्दाः। एते सर्वे किमन्ताः शब्दाः? कवि, रवि, कपि, ऋषि इत्यादयः शब्दाः इकारान्ताः शब्दाः। ज्ञातं वा? एवमेव अन्यविधशब्दाः अपि भवन्ति। गुरु शब्दः अस्ति। वर्णविभागं दर्शयामि। वदन्तु। ग उ ऋ उ। गुरु शब्दः। अन्यं शब्दं वदामि, यथा भानु शब्दः। वदन्तु। भानु शब्दः। अन्यं शब्दं वदामि, साधु शब्दः। वदन्तु। गुरु, भानु, साधु इत्यादि शब्दानाम् अन्ते उकारः अस्ति। अन्ते कः वर्णः अस्ति? अन्ते उकारः अस्ति। अतः एते सर्वे उकारान्ताः शब्दाः। किमन्ताः शब्दाः? एवमेव विष्णु, प्रभु इत्यादयः शब्दाः अपि उकारान्ताः शब्दाः। ज्ञातं वा? इदानीं भवन्तः एकम् एकम् इकारान्तशब्दम् उकारान्तशब्दं वा वदन्तु। शब्दम् उक्त्वा वर्णविभागमपि वदन्तु। आरम्भं करोतु। लघु ल आ घ उ लघु उकारान्तः शब्दः। उत्तमम्।
भवान् वदतु। पटुः प तु प अ तु उ उकारान्तः शब्दः। उकारान्तः पटुशब्दः। उत्तमम्। हरिः ह अ र इ इकारान्तः शब्दः। बहु समीचीनम्। रिपुः र इ प उ उ उकारान्तः शब्दः। उकारान्तः शब्दः। विधु व इ ध उ उकारान्तः विधु शब्दः। उत्तमम्। शिशुः शु इ शु उ उकारान्तः शिशु शब्दः। विभुः व इ भ उ उकारांत शब्दः। उत्तमम्। मधु म अ द उ उकारांत मधु शब्दः। उत्तमम्। पति शब्दः प अ त इ इकारांत पति शब्दः। उत्तमम्। पति शब्दः। उत्तमम्। अग्निः अ ग न इ अग्निः इकारांत शब्दः। रघुः ऋ आ घ उ उकारांत रघु शब्दः। गिरि ग इ र इ इकारांत गिरि शब्दः। अरिः अ र इ इकारांत अरि शब्दः। अब आप जान गए होंगे कि प्रातिपदिक का वर्ण विभाग करने से अंतिम वर्ण का ज्ञान होता है, जिससे हम उसका अंत निर्णय कर सकते हैं। वयम् इदानीम् एकं सुभाषितं शृणुमः। प्रारभ्यते न खलु विघ्नभयेन नीचैः। प्रारभ्य विघ्नविहता विरमन्ति मध्याः। विघ्नैः पुनः पुनरपि प्रतिहन्यमानाः। प्रारब्धमुत्तमजनाः न परित्यजन्ति। प्रारब्धमुत्तमजनाः न परित्यजन्ति। प्रारभ्यते न खलु विघ्नभयेन नीचैः। प्रारभ्य विघ्नविहता विरमन्ति मध्याः। विघ्नैः पुनः पुनरपि प्रतिहन्यमानाः। प्रारब्धमुत्तमजनाः न परित्यजन्ति। न परित्यजन्ति। सुभाषितस्य अर्थः एवमस्ति। लोके त्रिविधाः जनाः भवन्ति। अधमाः, मध्यमाः, उत्तमाः इति। अधमाः जनाः, सामान्याः जनाः किं कुर्वन्ति? कस्यचित् कार्यस्य आरम्भं कुर्मः चेत् अग्रे विघ्नः भवति इति कल्पनां कृत्वा ते कार्यस्य आरम्भमेव न कुर्वन्ति। मध्यमाः जनाः किं कुर्वन्ति? कार्यस्य आरम्भं कुर्वन्ति, परन्तु मध्ये विघ्नः आगतः इति कृत्वा कार्यं परित्यजन्ति। किन्तु उत्तमाः जनाः न तथा। ते पुनः पुनः विघ्नैः पीड्यमानाः भवन्ति चेदपि कार्यं न परित्यजन्ति। अन्तपर्यन्तमपि कार्यं कृत्वा तत्र सफलतां सम्पादयन्ति। ते उत्तमाः जनाः। प्रारब्धम् उत्तमजनाः न परित्यजन्ति। सुभाषित का अर्थ
सामान्य लोग विघ्न होने की संभावना से कार्य का आरंभ ही नहीं करते। कई लोग कार्य का आरंभ करते हैं, लेकिन जब कोई विघ्न आता है तो उससे डरकर कार्य छोड़ देते हैं। वे लोग मध्यम लोग होते हैं। महापुरुष तो बार बार विघ्न आने पर भी आरंभ किया हुआ काम को नहीं छोड़ते हैं। धन्यवादः। नमो नमः। इसी के साथ ये पाठ समाप्त होता है। अगले पाठ में हम फिर मिलेंगे। तब तक के लिए धन्यवाद।